नमस्कार मित्राणि शुभसन्ध्या। परीक्षायाः पूर्वम् अद्य वयम् अन्तिमत्वेन एकस्य अभ्यासपत्रस्य अभ्यासं कुर्मः। अद्यापि वयं संस्कृतशिक्षणसन्दर्भे 30 प्रश्नानाम् अत्र चर्चां कुर्मः। भवन्तः इतः पूर्वं यदि अस्माकं संस्कृत कीनोट् न दृष्टवान् तर्हि तद् इदानीम् अस्माकं वीडियो मध्ये उपलब्धः अस्ति, प्लेलिस्ट् मध्ये उपलब्धः अस्ति। परीक्षायाः पूर्वं गमनात् पूर्वं तद् एकवारं दृष्ट्वा गच्छन्तु, बहु लाभदायकः अस्ति। अस्तु, इदानीं वयम् अस्माकम् एतस्य सत्रस्य आरम्भं कुर्मः। प्रथमः प्रश्नः अस्ति, कुत्र शब्दविदः शब्दार्थयोः अभेदः सम्बन्धः स्वीकुर्वन्ति? चत्वारः विकल्पाः सन्ति। अर्थविज्ञाने, पदविज्ञाने, वाक्यविज्ञाने, ध्वनिविज्ञाने। बहु सरलः प्रश्नः अस्ति। भवन्तः अपि एतस्य उत्तरं दातुमपि कामेण्ट् बाक्स् मध्ये अर्हन्ति। कुत्र शब्दविदः शब्दार्थयोः अभेदं सम्बन्धं स्वीकुर्वन्ति? ये उत्तरं जानन्ति तेषां कृते प्रश्नः अपि अत्यन्तं सरलः अस्ति, किन्तु ये उत्तरं न जानन्ति तेषां कृते अत्र किञ्चित् सामान्यरूपेण अहं बोधयामि। प्रश्नः अत्र पृच्छति, शब्द पुनश्च शब्दस्य अर्थः, एतयोः मध्ये सम्बन्धः कस्मिन् शास्त्रे भवति अथवा कस्मिन् विज्ञाने भवति? अत्र सम्यक् उत्तरं भवति अर्थविज्ञानम् इति। किमर्थम् इत्युक्ते अर्थविज्ञाने किं भवति, प्रत्येकस्य शब्दस्य विषये अत्र संरचना अस्ति। पदविज्ञाने पदविषये केवलं लिखितं भवति, तथा वाक्यविज्ञाने किञ्चित् अधिकं गच्छति, ध्वनिविज्ञाने उच्चारणसन्दर्भे अस्ति। अतः अर्थविज्ञानम् इति सम्यक् भवति। अग्रिमः प्रश्नः अस्ति, लौकिकसंस्कृतं कस्मात् विकसितं? लौकिकसंस्कृतं कस्मात् विकसितम् इति प्रश्नः अस्ति। अत्र ग्रीक् इति स्थाने गीभा अभवत्, ग्रीक् भाषातः, पालीभाषायाः, वैदिकसंस्कृतात्, प्राकृतभाषातः। जानीमः वयं संस्कृतं द्विविधं वर्तते, एकमस्ति वैदिकसंस्कृतम्, अपरं भवति लौकिकसंस्कृतं। लौकिकसंस्कृतं सर्वदा वैदिकसंस्कृतेः परमेव आगच्छति, अतः अत्र समीचीनम् उत्तरं भवति वैदिकसंस्कृतम् इति। वैदिकसंस्कृतात् एव लौकिकसंस्कृतस्य उत्पत्तिः भवति। परवर्ती प्रश्नः अस्ति, कुत्र स्वरयन्त्रस्य मुखस्य च उपयोगात् परिश्रमः अधिकः भवति? अर्थात् कस्मिन् क्षेत्रे स्वरयन्त्र अर्थात् जिह्वा इति अपि वक्तुम् अर्हामः, स्वरयन्त्रस्य पुनश्च मुखस्य च उपयोगात् परिश्रमः अधिकः भवति? लेखने, स्वस्वरपठने, श्रवणे, मौनपठने? अयं प्रश्नः पठनकौशलसन्दर्भात् एव अस्ति। कुत्र भवति? सस्वरपठने। सस्वरपठने अधिकबलं गच्छति, मौनपठने न्यूनं भवति। मौनपठने तथा परिश्रमः न भवति। अतः वैज्ञानिकः, मनोवैज्ञानिकाः अपि वदन्ति, शिक्षा मनोवैज्ञानिकाः वदन्ति, सस्वरपठनेन सस्वरपठन अपेक्षया मौनपठनः हितकरः भवति, यतोहि सस्वरपठने अधिकबलं गच्छति। अग्रिमः प्रश्नः अस्ति, विद्यालयपत्रिका छात्राणां किं वर्धयति? विद्यालयपत्रिका छात्राणां किं वर्धनं करोति? पाठनकौशलस्य वर्धनं करोति, भाषणकौशलस्य, लेखनकौशलस्य, श्रवणकौशलस्य? सम्यक् उत्तरं ये जानन्ति ते अत्र कामेण्ट् बाक्स् मध्ये उत्तरं वक्तुम् अर्हन्ति। शिक्षणपत्रिका अर्थात् मेगाजिन् इति वक्तुम् अर्हामः वयं। मेगाजिन् द्वारा अस्माकं कः लाभः अस्ति? अस्माकं वा पठनकौशलस्य लाभः भवति, अथवा भाषणकौशलस्य, लेखनकौशलस्य वा श्रवणकौशलस्य? सम्यक् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। विद्यालयपत्रिकाद्वारा अर्थात् मेगाजिन् इति वक्तुं शक्नुमः, विद्यालयपत्रिकाद्वारा छात्राणां लेखनकौशलस्य वृद्धिः भवति। ये छात्राः तथा लेखितुं समर्थाः न भवन्ति, ते अपि यदा पत्रिकानिमित्तं लिखन्ति तदा तेषां लेखने सामान्यरूपेण परिवर्तनं भवति। अतः विद्यालयपत्रिकाद्वारा छात्राणां लेखनप्रक्रियायाः वृद्धिः भवति, लेखनकौशलस्य वृद्धिः भवति। अग्रिमः प्रश्नः अस्ति, कस्यां पद्धत्यां शब्दसौन्दर्यं पुनश्च अर्थचमत्कारस्य रसानुभूतये च स्थानं नास्ति? कस्यां पद्धत्यां? पाठ्यपुस्तकपद्धति वा अन्वयपद्धति, व्याकरण अनुवादपद्धति वा प्रत्यक्षपद्धति? शब्दसौन्दर्य अर्थात् शब्दस्य सौन्दर्य प्रायतः भवति प्रत्यक्षपद्धत्यां गद्यपाठने एव एतस्य प्रयोगः कदाचित् वयं द्रष्टुं पारयामः। पुनश्च अग्रे अस्ति
पाठ्यपुस्तकपद्धति अर्थात् यानि यानि अस्माकं पाठ्यपुस्तकानि सन्ति तेषाम् अपि वयम् उपयोगं कुर्मः चेत् तत्रापि वयं शब्दस्य सौन्दर्यं पुनश्च रसानुभूतिः इत्यादि प्राप्तुम् अर्हामः। किन्तु अन्वयद्वारा तु रसानुभूतिः अपि प्राप्नुमः वयं, किन्तु व्याकरणपद्धतिद्वारा किं भवति न वयं शब्दस्य सौन्दर्यं प्राप्नुमः न हि पुनश्च अर्थस्य अपि ज्ञानम् अस्माकं भवति, केवलम् अत्र अनुवादं भवति। हाँ, विषय अवबोधने सरलं भवति, किन्तु अत्र तथा व्याकरणज्ञानं न प्राप्तं भवति, पुनश्च साहित्यज्ञानमपि तथा प्राप्तं न भवति। अग्रिमप्रश्नः अस्ति अन्वयपद्धतितः एव, खण्डान्वयपद्धत्यां प्रश्नाः कीदृशाः भवन्ति? अन्वयपद्धति जानीमः वयं द्विविधमिति। अन्वयकं भवति, हाँ, अत्र प्रश्न एवमस्ति, खण्डान्वयपद्धत्यां विशेषणानां ज्ञानाय कीदृशाः प्रश्नाः भवन्ति? किञ्चित् परिवर्तनम् अहं कृतवान्, स्वयं भिन्नं चिन्तितवान्। हाँ, खण्डान्वयपद्धत्यां विशेषणानां ज्ञानाय कीदृशः प्रश्नः समीचीनः अस्ति। अन्वयपद्धतिः तु जानीमः एव, अन्वयपद्धतिः द्विविधं भवति। बहुजनाः अपि वदन्ति अन्वयपद्धतिः त्रिविधं महोदय, त्रिविधं, किन्तु सम्यक् अस्ति अन्वयपद्धतिः द्विविधमेव। सर्वत्र अपि प्रयोगः अन्वयपद्धतिः द्विविधम् इति भवति। अस्माकम् उत्कलसर्वकारपक्षतः यत् पुस्तकम् अस्ति तत्रापि द्विविधमिति लिखितमस्ति। एकमस्ति खण्डान्वयः, अन्यमेकमस्ति दण्डान्वयः इति। अतः अन्वयपद्धतिः द्विविधमेव भवति। हाँ, अन्वयव्यतिरेक इति कुत्रचित् वयं द्रष्टुं पारयामः, इत्युक्ते रेन्बो यदि कश्चन गैड् व्यवहारं करोति तत्र अस्ति। यतोहि ते अन्यप्रदेशस्य पुस्तकानाम् अवलोकनं कुर्वन्ति, अतः तत्र भिन्नरूपेण लिखितमस्ति। किन्तु मूलरूपेण अन्वयपद्धतिः द्विविधं, खण्डान्वय पुनश्च दण्डान्वय। खण्डान्वयपद्धतिः प्रश्नोत्तरात्मकपद्धतिः भवति। अतः खण्डान्वयपद्धत्यां यदि वयं विशेषणस्य यदि चयनं कर्तुम् इच्छामः तदा अस्माकं प्रश्नः कीदृशः भवेत्? प्रारम्भिकसमये कर्तृपदनिमित्तं कः गच्छति इति प्रश्नः भवति, किन्तु विशेषणस्य ज्ञाने प्रश्नः कीदृशः भवेत्? अत्र चत्वारः विकल्पाः सन्ति, कः हसति, कः कुत्र अस्ति, किं करोति, कीदृशः बालकः। सम्यक् उत्तरं ये जानन्ति ते तु प्रायः लिखितवन्तः एव। अत्र सम्यक् उत्तरं भवति कीदृशः बालकः इति। अत्र बालकः विशेष्य अस्ति, तस्य विशेषणं भवति कीदृशः इति बालकः। कृष्णकाय बालकः, स्थूलः बालकः, कृशः बालकः, यत्किमपि भवितुम् अर्हति तदेव तत्र उत्तरम् आगच्छति। अग्रिमप्रश्नं प्रति गच्छामः। कदा गद्यशिक्षणस्य समीचीनं भवेत्? अस्माकं गद्यशिक्षणं कदा समीचीनं भवति? वाक्यशिक्षणविधीनां परित्यज्य अन्वितिशिक्षणविधीनां स्वीकरोति चेत् कदापि भवितुं न अर्हति एव। अन्विति इत्युक्ते तु आगच्छति, अग्रिमविकल्पः अस्ति अन्वितिशिक्षणविधानं परित्यज्य वाक्यशिक्षणविधानं स्वीक्रियते चेत्, एकैकं वाक्यं स्वीकृत्य बोधयते चेत्, पुनः अन्तिमत्वेन अस्ति वाक्यशिक्षणविधानेन बोधयते चेत्। चत्वारः विकल्पाः अस्ति, ये सम्यक् उत्तरं जानन्ति बाक्स् मध्ये लिखन्तु। किञ्चित् पुनः विकल्पानां किञ्चित् स्पष्टतां करोमि। अत्र एकः पदः निश्चितः अस्ति, अन्विति इति। अन्विति इत्युक्ते किम्? अन्विति इत्युक्ते भवति सरलं वाक्यबिन्दुम् इति वक्तुं शक्नुमः, किन्तु वाक्यविधानम् इत्युक्ते वाक्यनिर्माणम् इति चिन्तयतु। अतः सरलं किम् अस्ति, यदा वयं छात्राणां कृते एकम् पदं दद्मः, तेषां वाक्यरचनां कथं भवति इति बोधयामः, तर्हि तु विलम्बः भविष्यति शिक्षादानम्। अतः सरलपद्धतिः का भवति? अन्वितिपद्धतिः। अत्र सरलरूपेण वयम् अर्थान् वाक्यस्य अर्थं वदामः, अनन्तरं सः तस्य वाक्यस्य अर्थमपि जानाति। अतः अत्र समीचीनविकल्पः भवति प्रथमविकल्पः एव। वाक्यशिक्षणविधानं परित्यज्य यदि अन्वितिं यदि वयम् आचरामः, अन्वितिं यदि चालयामः, तर्हि अस्माकं शिक्षादानं सरलं भवति। अग्रिमप्रश्नः अस्ति खण्डान्वयपद्धत्यां कीदृशाः प्रश्नाः भवन्ति? वयं तु जानीमः एव खण्डान्वयपद्धतिः, पूर्वमेव स्पष्टतां कृतवान्। अन्वयं पद्धतिः द्विविधं, दण्डान्वय, खण्डान्वयपद्धतिः, प्रश्नोत्तरपद्धतिः भवति। अतः प्रश्नोत्तरपद्धत्या अथवा खण्डान्वयपद्धतिः प्रश्नाः कीदृशाः भवन्ति? व्याकरणाधारिताः भवन्ति अथवा साहित्याधारितः, विश्लेषणात्मिका अथवा उपयुक्तेषु किमपि न। सम्यक् उत्तरं ये जानन्ति ते तु प्रायः लिखितवन्तः। अत्र सम्यक् उत्तरं भवति साहित्याधारितः। खण्डान्वयपद्धत्यां व्याकरणज्ञानं न भवति, दण्डान्वयपद्धत्यां व्याकरणज्ञानं वर्धनं भवति, किन्तु खण्डान्वयद्वारा छात्राणां बोधने सरलतां भवति। अग्रिमप्रश्नः अस्ति परीक्षा केवलं प्रमाणपत्रस्वीकरणाय, परीक्षा केवलं प्रमाणपत्रं स्वीकरणाय, मुख्यमेव ज्ञानार्जनाय न तु गौणम् एव।
अधोलिखितेषु का परीक्षा सा भवति। अधो ये परीक्षाः सन्ति लिखिताः सन्ति तेषु का परीक्षा केवलं ज्ञानार्जनाय एव मुख्यं भवति, न तु क्षम्यतां प्रमाणपत्रस्वीकरणाय मुख्यं भवति, न तु ज्ञानार्जनाय। मौखिकपरीक्षा वा वस्तुनिष्ठपरीक्षा अथवा निबन्धरूपपरीक्षा अथवा एतेषु किमपि न। सम्यक् उत्तरं ये जानन्ति लिखन्तु एव। एतेषु परीक्षासु निबन्धरूप या परीक्षा भवति सा परीक्षा केवलं प्रमाणपत्रस्वीकरणाय एव उपयुक्ता भवति। एतया परीक्षया द्वारा छात्राणां ज्ञानवृद्धिः न भवति। यथा ये केपि इदानीं पर्यन्तं B.Ed मध्ये भवतु अथवा +2 +3 मध्ये ते यदा लिखन्तः आसन् निबन्धपरीक्षा तदा ते एक अन्विति अथवा अन्वितिद्वयं चाप्टर् द्वयमपि परित्यक्ते यदि पठन्ति चेत् समस्या अपि न भवति, किन्तु तथा वस्तुनिष्ठपरीक्षायां न भवति। अतः निबन्धलेखपरीक्षा केवलं ज्ञानार्जनाय उपयुक्ता न भवति, प्रमाणपत्रस्वीकरणाय उपयुक्ता भवति। अग्रिमप्रश्नः अस्ति कस्मिन् भाषाविज्ञाने भाषायाम् उपयुक्तानां सर्वेषां तत्त्वानां पारस्परिकविशिष्टे सन्दर्भे अध्ययनं क्रियते। प्रायोगिकभाषाविज्ञाने अथवा संरचनात्मकभाषाविज्ञाने, वर्णात्मकभाषाविज्ञाने, तुलनात्मकभाषाविज्ञाने। कस्मिन् भाषाविज्ञाने इत्युक्ते संरचनात्मकभाषाविज्ञाने किं भवति, भाषायाः पारस्परिकविशिष्टसन्दर्भे अध्ययनं भवति। प्रत्येकस्य वर्णस्य विषये चर्चा भवति, शब्दस्य विषये चर्चा भवति, कुत्र इत्युक्ते संरचनात्मकभाषाविज्ञाने भवति। अग्रिमं प्रश्नं प्रति गच्छामः। वाक्यं रसात्मकं काव्यम् अत्र अधस्तनेषु किं भवति? वाक्यं रसात्मकं काव्यम् अत्र अधस्तनेषु किं सम्यक् भवति? उत्तरं ये जानन्ति लिखन्तु कमेण्ट् बाक्स् मध्ये। लक्षणम् अनुलक्ष्यं प्रकल्पनं, लक्ष्यम् अनु लक्षणस्य प्रकल्पनम्, एकत् एव लक्ष्यप्रकल्पनम्, अन्यलक्षणं नास्ति। अयं प्रश्नः व्याकरणशिक्षणसन्दर्भात् एव अस्ति। अतः ये जानन्ति आरोह अवरोह पद्धति सन्दर्भे ते एतस्य उत्तरं दातुम् अत्यन्तसरलरूपेण सम्भवन्ति। वाक्यं रसात्मकं काव्यम् अधोलिखितेषु किं भवति? अत्र सम्यक् विकल्पः भवति द्वितीयविकल्पः, लक्ष्यम् अनुलक्षणस्य प्रकल्पनम् इति। अस्तु, अग्रिमप्रश्नः अस्ति खण्डान्वयपद्धत्यां क्रियाणां ज्ञानाय अधस्तनेषु कः प्रश्नः समीचीनः? अधोभागे ये प्रश्नाः सन्ति तेषु प्रश्नेषु कः प्रश्नः समीचीनः अस्ति? खण्डान्वयपद्धति अनुसारं कुतः आगच्छति, किमर्थं गच्छति, कः करोति, किं करोति? खण्डान्वयपद्धतिः भवति प्रश्नोत्तरात्मकपद्धतिः, पुनश्च मनोविज्ञानिपद्धतिः। एतस्यां पद्धत्यां प्रारम्भिकसमये कर्तृपदस्य एव अन्वेषणं भवति। अतः कर्तृपदानुगुणं कः प्रश्नः अस्ति एकवारं पश्यन्तु, विकल्पं पश्यन्तु। अतः अत्र सम्यक् विकल्पः भवति कः करोति इति। यतोहि अत्र कर्तृपदस्य अन्वेषणाय एव प्रश्नः अस्ति, अतः सम्यक् विकल्पः भवति कः करोति इति। अग्रिमप्रश्नः अस्ति संस्कृतभाषा किम् अस्ति इति प्रश्नः वर्तते। संस्कृतभाषा कीदृशी भाषा भवति? चत्वारविकल्पाः सन्ति एव, भवन्तः अपि एतस्य उत्तरं वक्तुम् अर्हन्ति। विश्लेषणात्मिका, अन्वेषणात्मिका, संश्लेषणात्मिका, पुनश्च उपयुक्तेषु किमपि न। संस्कृतभाषा कीदृशी भाषा अस्ति? अत्र सम्यक् उत्तरं भवति संस्कृतभाषा संश्लेषणात्मकभाषा भवति। अस्माकं संस्कृतभाषा संश्लेषणात्मकभाषा वर्तते। अधिकं चर्चां प्रत्येकप्रश्नविषये न करोमि, यतोहि पूर्वमेव वयम् एतादृशानां प्रश्नानां विषये चर्चां कृतवन्तः। सम्पूर्णपाठस्य सारांशः पुनरावृत्तिः शब्दविभञ्जनां कस्मिन् सोपाने भवति? यस्मिन् सोपाने भवति तद् किम्? अर्थात् प्रश्नः अस्ति कस्मिन् सोपाने अस्माकं किं भवति, प्रत्येकस्य नाम सारांशकथनं भवति, पुनश्च पुनरावृत्तिप्रश्नः आगच्छति, तदनु शब्दार्थविवेचनं भवति। एतत् सर्वं कस्मिन् सोपाने भवति? विकल्पाः सन्ति प्रस्तुतीकरणं, सामान्यीकरणं, प्रस्तावना, प्रयोगः, अनुप्रयोगः इति। अधोतः गच्छामि। प्रयोगः अनुप्रयोगः इति स्थाने किं भवति? अवबोधात्मकप्रश्नाः, तादृशः गृहकार्याणि, एतादृशानि एव कार्याणि एव आगच्छन्ति। प्रस्तावना तु प्रारम्भे आगच्छति एव विषयस्य उपस्थापनाय, पुनश्च प्रस्तुतीकरणमपि प्रस्तावनास्य एकः अंशः भवति। अतः अत्र समीचीनविकल्पः भवति सामान्यीकरणं। सामान्यीकरणम् अर्थात् सरलीकरणं।
सरलीकरणे एव किं भवति प्रत्येकस्य शब्दस्य अर्थं छात्रः जानाति पुनश्च पुनरावृत्तिप्रश्नान् अपि च तत्र जानाति सारांशं जानाति। प्रश्नः परीक्षणं सन्दर्भात् एव अस्ति। परीक्षासन्दर्भात् कदा सम्पूर्णपाठ्यक्रमस्य पठनस्य आवश्यकता न भवति इत्युक्ते यदि सर्वे प्रश्नाः निबन्धयुक्ताः भवन्ति, यदि प्रश्नाः वस्तुनिष्ठाः सन्ति, यदि प्रश्नाः मौखिकप्रश्नाः सन्ति अथवा उपयुक्तेस्तु किमपि न। सम्यक् उत्तरं ये जानन्ति लिखन्ति एव ते उत्तरं। यदा वयं किं कुर्मः अस्माकं परीक्षा निबन्धयुक्तः भवति, यदि सर्वे प्रश्नाः निबन्धयुक्तप्रश्नाः भवन्ति तस्मिन् काले अस्माकं पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता न भवति। यतोहि पूर्वमेव एतस्मिन् विषये स्पष्टतां कृतवान्। यतोहि अत्र विकल्परूपेण प्रश्नाः भवन्ति। यदि एकम् अन्वितिं त्यक्त्वा गच्छामः चेत् अन्ये अन्वितितः प्रश्नाः भवन्ति, अतः लेखने तथा क्लिष्टं न भवति। किन्तु तथा वस्तुनिष्ठपरीक्षायां न भवति। वस्तुनिष्ठपरीक्षायां सर्वे प्रश्नाः नाम सर्वेषु भागेषु प्रश्नाः आगच्छन्ति, अतः परीक्षा किञ्चित् कष्टदायकं भवति सर्वेषां कृते। अग्रिमः प्रश्नः अस्ति निबन्धरूपप्रश्नाः प्रतिशतम् अङ्कानां कृते परिमितः। परिमितः अर्थात् फिक्स् अस्ति एव कियत् अङ्कानां परीक्षा निबन्धयुक्तप्रश्नपत्रे निबन्धयुक्तप्रश्नाः कियत् भविष्यन्ति इति निर्धारितं भवति। 80 भागः 50 70 40, अर्थात् लाङ्ग् टैप् आफ् क्वश्चिन् एकं क्वश्चिन् पेपर् अस्ति। तत्र विद्यालयस्तरे वदामि एकं क्वश्चिन् पेपर् अस्ति, तत्र कियत् अङ्कानां लाङ्ग् टैप् आफ् क्वश्चिन् भविष्यति इति पूर्वमेव निर्धारितं भवति। अत्र सम्यक् उत्तरं भवति 50 इति। अग्रिमः प्रश्नः अस्ति शलाकापरीक्षा एका मौखिकपरीक्षा। अत्र शलाकाशब्दं कं सूचयति? परीक्षासन्दर्भे एव अस्ति। परीक्षा द्विविधा अस्ति, लिखितपरीक्षा पुनश्च मौखिकपरीक्षा। मौखिकपरीक्षा अपि द्विविधा वर्तते। एका भवति मौखिकपरीक्षा शलाकापरीक्षा, अन्या एका भवति साक्षात्कार। अत्र शलाकापरीक्षायां यत् शलाका भवति तत् किम् एकम् इति अत्र प्रश्नः अस्ति। लघुकाष्ठखण्डं, गृहं, कलमं, पुस्तकम्। अत्यन्तसरलः प्रश्नः अस्ति एव। लघुकाष्ठखण्डं भवति, तद् काष्ठखण्डं शिक्षकः यस्मिन् पुस्तके अथवा पट्टे संस्थापयति तद् पट्टं सम्पूर्णरूपेण वक्तव्यमेव छात्रस्य कर्तव्यं भवति। अग्रिमः प्रश्नः अस्ति पुनश्च परीक्षासन्दर्भात् एव अधस्तनेषु कः वस्तुनिष्ठपरीक्षायाः दोषः भवति? छात्राः परीक्षार्थं सन्नद्धाः भवन्ति न तु ज्ञानार्जनाय। सृजनात्मकशक्तिः लुप्ता भवेत्। प्राप्ताङ्कः योग्यतापूर्वकं न भवेयुः। अङ्कप्राप्त्यार्थं कण्ठस्थीकरणस्य एव प्रोत्साहः प्रद्यते। सम्यक् उत्तरम् अत्र भवति सृजनात्मकशक्तेः लुप्ता भवति। यतोहि यदि वयं वस्तुनिष्ठपरीक्षाः सन्ति तत्र उत्तरं पूर्वमेव निर्धारितं भवति, अतः वयं तत्र स्वस्य चिन्तनं कदापि संस्थापयितुं न शक्नुमः। अतः अत्र सम्यक् भवति उत्तरं सृजनात्मकशक्तिः लुप्ता भवति इति। अग्रिमं प्रश्नं प्रति गच्छामः। डेस् शिक्षणस्य केन्द्रबिन्दुः अस्ति। कश्चन एतत् कन्फ्यूस् प्रश्नः भवति। बहुवारम् एषः प्रश्नः भवति कः विद्यालयस्य अथवा शिक्षणकेन्द्रस्य केन्द्रबिन्दुः भवति। कुत्रचित् किं भवति छात्रः वदति, कुत्रचित् श्रेणीप्रकोष्ठः वदति। तथैव अत्र किम् अस्ति पश्यामः। विकल्पान् दृष्ट्वा अस्माकम् उत्तराणि चेतव्या। शिक्षकस्य शिक्षणस्य केन्द्रबिन्दुः कः अस्ति? उद्देश्यं, महत्त्वं, पाठ्यपुस्तकं, पाठ्यक्रमः इति। एवं प्रकार 4 विकल्पाः सन्ति। सम्यक् उत्तरं ये जानन्ति ते तु कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। अस्माकं शिक्षणस्य महत्त्वं कः वर्तते इति, अथवा मुख्यस्थानं कः स्वीकरोति। उद्देश्यं, महत्त्वं, पाठ्यपुस्तकं, पाठ्यक्रमः। अस्माकं यत् पाठ्यपुस्तकं भवति तदेव शिक्षणस्य अस्माकं केन्द्रबिन्दुः भवति। अग्रिमं प्रश्नः। यतोहि उद्देश्यं शिक्षणस्य कश्चन अंशः, उद्देश्यं महत्त्वं भवति, तथैव पाठ्यक्रमः अपि शिक्षणस्य अंशः भवति, किन्तु केन्द्रबिन्दुः भवति पाठ्यपुस्तकं। विद्यालये शिक्षकान् शिशुगीतानि, अभिनयगीतानि पुनश्च विभिन्नाः कथाः, श्लोकाः च छात्राणां ज्ञानं वर्धयति। अर्थात् छात्राणां कीदृशं ज्ञानं वर्धयति? ज्ञानं वर्धयति इत्युक्ते अत्र कीदृशं ज्ञानं छात्राणां वर्धयति? विद्यालये शिक्षकाः शिशुगीतानि, अभिनयगीतानि, विभिन्नाः कथाः, श्लोकाः छात्राणां किं ज्ञानं वर्धयति इति प्रश्नः अस्ति। विकल्पाः सन्ति पठनं, पुनश्च पठनं, श्रवणं, भाषणं, लेखनम्। एतेन छात्राणां किं भवति? श्रवणम् एव भवति। अतः छात्राणाम् अनेन किं भवति? श्रवणज्ञानस्य एव वृद्धिः भवति। सम्यक् उत्तरम् अत्र भवति श्रवणम् इति। अर्थात् शिशुगीतानि शृणोति, अभिनयगीतानि पश्यति, शृणोति,
पुनश्च कथाः सन्ति, श्लोकाः सन्ति, एतत् सर्वं छात्रः किं करोति, केवलं शृणोति, श्रुत्वा एव स्वस्य स्मरणे स्थापयति। अतः अनेन छात्रस्य श्रवणशक्तेः विकासः भवति। छात्रः प्रत्येकस्य शब्दस्य उच्चारणं पश्यति। अग्रिमं प्रश्नं प्रति गच्छामः। विदेशीयभाषाणाम् अध्यापनाय कुत्र व्याकरणपद्धत्या समुद्धृता? अर्थात् प्रारम्भिकसमये कस्मिन् देशे व्याकरणपद्धत्याः आरम्भः भवति इति प्रश्नः अस्ति। यूरोपदेशेषु अमेरिकायां, भारते, उत्कले। देशः इति पृच्छति, अत्र विदेशीयभाषाणाम् अध्यापने कुत्र? अतः भवन्तः ज्ञातुम् अर्हन्ति स्वयमेव समुचित उत्तरं किं भवति। प्रारम्भिकसमये यूरोपीयदेशेषु एव व्याकरणपद्धत्याः आरम्भः भवति एव। तत्रैव प्रारम्भिकसमये अनुवादद्वारा छात्रान्ते पाठयन्तः आसन्। इदानीं ते प्रत्यक्षपद्धतिद्वारा पाठयन्ति, किन्तु तदा किं ते अनुवादशिक्षणद्वारा एव विषयान् पाठयन्तः आसन्, अन्यविषयान्। अतः अत्र समुचितविकल्पः भवति यूरोपीयदेशेषु इति। अग्रिमप्रश्नः अस्ति, खण्डान्वयपद्धत्यां कर्तृसम्बन्धान् पदान् अन्वेषणाय कः प्रश्नः समीचीनः भवति? कर्तृपदस्य अन्वेषणाय कः प्रश्नः समीचीनः? पूर्वमेव एतादृशप्रश्नान् अहं पृष्टवान्। कर्तृपदमिति किञ्चित् सर्वे स्मरणे स्थापयन्तु। अतः कर्तृपदं किं भवितुम् अर्हति, किञ्चित् एतदपि चिन्तनीयं भवति। कर्तृपदं प्रष्टुं कः भवति, कः पठति इति अत्र समुचितम् उत्तरं भवति। यतोहि किम् इति पृच्छति चेत् तत्र कर्मपदस्य आगमनं भवति। कुत्र इति पृच्छति चेत् सप्तमविभक्ति आगमिष्यति। कदा इति पृच्छति चेत् तत्रापि सप्तमविभक्ति आगच्छति। अतः अत्र समीचीनविकल्पः भवति कः पठति इति। यतोहि कः अपि अत्र प्रथमविभक्त्याम् अस्ति। प्रथमविभक्त्यां यः भवति तस्य सर्वदा कर्तापदम् एव भवति वा कर्ताकारकः भवति। अतः सम्यक् उत्तरम् अत्र कः पठति इति भवति। अग्रिमः प्रश्नः, तत्सत्त्वे तत्सत्त्वम् एतस्य अर्थं किम् अस्ति? तत् सत्त्वे तत्सत्त्वम्। चत्वारविकल्पः, सत्तासत्त्वम्, अन्वयः, तत्सत्त्वासत्त्वम्, एतेषु किमपि न इति। अत्र सम्यक् विकल्पः भवति तत्सत्त्वे तत्सत्त्वम्, एतस्य समुचितविकल्पः भवति अन्वयः इति। अग्रिमप्रश्नं प्रति गच्छामः। कविभिः काव्यस्य परिभाषा लक्षणानि च उक्तानि, अधस्तनेषु समीचीनं निरूपयत। कविः अस्ति, सः किम् अकरोत्? काव्यस्य परिभाषा पुनश्च लक्षणानि इत्यादि विषयेषु उक्तवान्। अतः अधस्तने असमीचीनं निरूपयत। समीचीनं नास्ति, असमीचीनं किम् अस्ति? वाक्यं रसात्मकं काव्यं, पुनश्च अग्रे अस्ति रीतिः आत्मकाव्यं, पुनश्च अपादपदसन्ताप्तः काव्यम् आख्यायिका कथा, रमणीचार्य प्रतिपादिकः शब्दः काम्यः। एवं प्रकारेण चत्वारः विकल्पाः अत्र सन्ति। अत्र प्रायः उदाहरणत्रयं विकल्पत्रयमेव पद्यसन्दर्भात् एव वर्तन्ते। प्रथमः, द्वितीयः, अन्तिमः, एते सर्वे पद्यस्य अथवा काव्यस्य एव परिभाषा भवन्ति। किन्तु अपादः पदसन्तातः काव्य आख्यायिका कथा एतद् भवति गद्यसन्दर्भीयः भवति। अतः अत्र समुचितविकल्पः भवति तृतीयविकल्पः एव भवति अत्र समुचितविकल्पः। अपादपदसन्तातः काव्यम् आख्यायिका कथा इति सम्यक् भवति। षड्विंशतिप्रश्नः अस्ति, कस्मिन् विज्ञाने योग्यता आकाङ्क्षा पुनश्च आसक्तीनां निरूपणं क्रियते? कस्मिन् विज्ञाने योग्यता आकाङ्क्षा आसक्तीनां निरूपणं भवति इति प्रश्नः अस्ति। सम्यक् उत्तरं ये जानन्ति ते तु कमेण्ट् बाक्स् मध्ये एव लिखितुम् अर्हन्ति एव। एतस्य सम्यक् उत्तरं किं भवति? ध्वनिविज्ञाने अथवा वाक्यविज्ञाने अथवा पदविज्ञाने अथवा अर्थविज्ञाने। योग्यता आकाङ्क्षा आसक्ति एतानि सर्वाणि वयं कुत्र पश्यामः? नाम वाक्ये एव एते सर्वे आगच्छन्ति। केवलम् एकस्मिन् पदे तु न आगच्छति, ध्वनिमध्ये तु न दृश्यते एव। अतः एतेषाम् आगमनं कुत्र भवति? वाक्ये एव भवति। अतः अत्र सम्यक् उत्तरं भवति वाक्यविज्ञाने इति। वाक्यं द्रष्टव्यं, तस्य योग्यता का अस्ति, तत्र का योग्यता अस्ति, पुनश्च अन्यकाव्येन सह तस्य तुलनां कर्तुं शक्नुमः। अतः वाक्यं न भवति, अत्र किं वाक्यमेव भवति, अत्र पदं न भवति, क्षम्यताम्। अग्रे पश्यामः। केन विचारग्रहणं भवति? विचारणं ग्रहणं केन पद्धतिद्वारा भवति? पठनेन, पठनं द्वारा वा लेखनेन, लेखनं द्वारा। सम्यक् उत्तरं ये जानन्ति तु वक्तुम् अर्हन्ति एव। विचारग्रहणाय सम्यक् पद्धतिः का अस्ति इति प्रश्नः अस्ति। विचाराणां ग्रहणं पठनकौशलद्वारा एव भवति।
पठनकौशलद्वारा वयं विचारणं ग्रहणं कुर्मः, पुनश्च लेखनम् अथवा लेखनेन अथवा लेखनद्वारा एव वयं तस्य परिप्रकाशनं कुर्मः। अतः अत्र सम्यक् उत्तरं भवति। विचारग्रहणं निमित्तं तु सोपानद्वयं भवति, एकमस्ति श्रवणम्, अन्यमेकम् अस्ति पठनम्। अतः पठनद्वारा किं भवति, विचारग्रहणं भवति, अतः पठनेन इति सम्यक् उत्तरं भवति। अग्रिमः प्रश्नः अस्ति, व्याघ्री यथा हरेत् पुत्रान् द्रष्टाभ्यां न च ताडयेत् एतद् अनुसारं छात्राणां ज्ञानं वर्धते। अग्रे एकं सुभाषितं लिखितमस्ति यस्य अर्थं भवति, यदा व्याघ्रिः तस्य अमत्यान् नयति अत्र पुत्रान् नयति अन्यत्र, तदा किं भवति, सः द्रष्टान्ते अर्थात् दन्तानां मध्ये मुखे एव संस्थाप्य एव नयति। तदा यदा सः नयति स्वपुत्रं, तदा तं पुत्रं कदापि कष्टमपि न भवति। एतत् छात्राणां कीदृशज्ञानस्य वर्धनं भवति, अनेन छात्राणां श्रवणज्ञानस्य वृद्धिः भवति। ते क्षम्यताम्, अत्र श्रवणं न, पठनज्ञानस्य पठनकौशलस्य विकासं भवति। अत्र पठनम् इति स्थाने श्रवणम् इति उक्तवान्। व्याघ्री यथा हरेत् पुत्रान् द्रष्टाभ्यां न च ताडयेत्, एतद् वाक्यं भवन्तः माध्यमिकशिक्षापरिषद उत्कलसर्वकारपक्षतः यत् प्रकाशितं भवति तत्रैव एतद् वाक्यम् अस्ति। तदनुगुणं किं भवति, छात्राणां पठनकौशलस्य एव वृद्धिः भवति। अग्रिमः प्रश्नः अस्ति, आकारेण सह इकारस्य मेलनेन एकार एकादेशः भवति। आ इ आ प्लस् इ इजुकल् टु ए इति उक्त्वा महा इन्द्रः महेन्द्रः शिक्षकवत्। अत्र का पद्धतिः भवति इति प्रश्नः अस्ति। अत्र भवन्तः पश्यन्तु, व्याकरणसन्दर्भे भवति, अतः अन्वय पुनश्च प्रत्यक्षपद्धतिः न भवति। आरोहपद्धतिः अवरोहपद्धतिः पद्धतिद्वयं वर्तते। अतः आरोहपद्धत्यां किं भवति, प्रारम्भिकसमये उदाहरणम् आगच्छति। अत्र उदाहरणं नास्ति, उदाहरणं तृतीयस्थाने अस्ति। प्रारम्भिकसमये किमस्ति, सूत्रमस्ति, सूत्रं भवति, अनन्तरं किं भवति, नियमनिर्धारणम्, अनन्तरम् उदाहरणं, पुनश्च परीक्षणम्, एवं एतद् भवति आरोहपद्धत्याः नियमः। अतः क्षम्यताम्, अवरोहपद्धत्याः नियमः। अतः अत्र आरोहपद्धतिः अपि असमीचीनं भवति, अत्र समीचीनपद्धतिः भवति अवरोहपद्धतिः इति। अवरोहपद्धत्यां प्रारम्भिकसमये नियमः भवति, अनन्तरं नियमस्य स्पष्टतां भवति, पुनश्च तदनु उदाहरणम् आगच्छति, पुनः अन्ते एव तस्य परीक्षणं भवति। इदानीम् अन्तिमं प्रश्नं प्रति गच्छामः। हर्वर्ड् महोदयेन पाठ्ययोजनायाः निर्माणेन च सोपानानि स्थिरीकृतानि, कः तस्य योजनायाः अन्तर्गतः न भवति। अर्थात् हर्वटीयपञ्चपद्धत्याः अंशः कः नास्ति इति अत्र प्रश्नः अस्ति। उद्देश्यलेखनं, द्वितीयः अस्ति प्रस्तावना पुनश्च प्रस्तुतीकरणं, तृतीयः अस्ति तुलना पुनश्च अमूर्तीकरणं, सामान्यीकरणम्, अन्ते अस्ति प्रयोगः अनुप्रयोगः। एतस्य उत्तरं ये जानन्ति तु कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति एव। एतस्य सम्यक् उत्तरं भवति उद्देश्यलेखनम् इति भवति। उद्देश्यलेखनं पञ्चसोपानेषु एव नास्ति। प्रस्तावना भवति, पूर्वं प्रश्नः भवति, हर्वटीयपञ्चपद्धतिः का भवति इत्युक्ते प्रारम्भिकसमये प्रस्तुतिः भवति, तदनु उपस्थापना, तुलना पुनश्च प्रयोगः अस्ति, ततः पूर्वं भवति आत्मीकरणम्। एवं प्रकारेण पञ्चपद्धतयः एव वर्तन्ते हर्वटीयः, किन्तु तेषु उद्देश्यकथनं न आगच्छति एकस्य अंशे। अतः अत्र समीचीनविकल्पः भवति उद्देश्यकथनम् इति। मित्राणि, एवं प्रकारेण केचन प्रश्नाः आसन् अद्यतनः एव। एतेषु विषयेषु अपि अस्माकं चर्चा अपि सामान्यरूपेण सञ्जाता एव। वयं मित्राणि पुनः मिलामः अग्रिमदिवसे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।